सौन्दर्यलहरी। शिवः शक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशला स्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्चि सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं सौरिः कदमपि सहस्रेण शिरसां हरः संक्षुद्यैनं भजति भसितोद्धूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्यामभयवरदो दैवतगणा स्त्वमेकानैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम्। शरण्ये लोकानां तव हि चरणावीव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं। पुराणारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा। मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। अनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखा वसन्तः सामन्तो मलयमरुदायो धनरदः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपामपाङ्गात्ते। लब्ध्वा जगदिदमनङ्गो विजयते क्वनत्काञ्चीदामा करिकलभकुम्भस्तननता। परीक्षीणामध्ये परिणतशरच्चन्द्रवदना धनुर्भाणान् पाशं शृणमपि दधाना करतलैः। पुरस्तादास्तां नः पुरमदितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते। मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां। भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथम्। सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैश्चरणयुगलां तर्विगलितैः। प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगनिभमद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोर्नवभिरपि मूलप्रकृतिभिः। चतुश्चत्वारिंशद्वसुदलकलास्रत्रिवलयत्रिरेकाभिः सार्धं तव शरणकोणाः परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः। यदा लोकौत्सुक्यादमरललनायान्ति मनसा तपोभिर्दुष्प्रापामपि गिरिशसायुज्य पदवीं नरं वार्षीयां संनयनविरसं नर्मसु जडं तवापाङ्गालोके पतितमनुधावन्ति शतशः। गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्त्रुट्यत्काञ्च्यो विगलितदुकूला युवतयः। क्षितौ 56.50 हुताशे 62 54 दिवि 62 मनसि च 64 ये मयूखास्तेषामप्युपरि तव पादाम्बुजयुगं शरञ्ज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्रानस्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निनिधते। मधुक्षीरद्राक्षा मधुरी मधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं। विरिञ्चि प्रेयस्यास्तरुणतरशृङ्गारलहरी गभीराभिर्वार्भिर्विदधति सतां रञ्जनममी। सावित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिर्वसिन्याद्याभिस्त्वां सहजननि संशितयति यः सकर्ता काव्यानां भवति महतां भङ्गिरुचिभिर्वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिर्दिवं सर्वामुर्वीमरुणिमणिमग्नां स्मरति यः। भवन्त्यस्यत्रस्यद्वनहरिणशालीननयनाः सहोर्वस्यावस्याः कति कति न गीर्वाणगणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्थं ध्यायेत्यो हरमहिषिते मन्मथकलां। स सद्यः संक्षोभं नयति वनिता इत्यतिलघा। त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगां। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं। हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः। ससर्पाणां दर्पं शमयति शकुन्ताधिप इव। ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया। तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं। निषण्णां षण्णामप्युपरि कमलानां तव कलां। महापद्माटव्यां हृदितमलमायेन मनसा। महान्तः पश्यन्तो दधति परमाह्लादलहरीं। भवानि त्वं दासे मयि वितर दृष्टिं सकरुणाम्। इति स्तोतुं वाञ्छन् कन्धयति भवानि त्वमिति यः। तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं। मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदां। त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा। शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत्। यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं। कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटं। जगत्सूते धाता हरिरवति रुद्रः क्षपयते। तिरस्कुर्वन्नेतत्त्वमपि वपुरीशस्तिरयति। सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवा। स्तवाज्ञामालम्भ्या क्षणचलितयोर्भ्रूलतिकयोः। त्रयाणां देवानां त्रिगुणजनितानां तव शिवे। भवेत् पूजा पूजा तव चरणयोर्या विरचिता। तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे। स्थिता ह्येते शश्वन्मुकुलितकरोत्तंसमकुटाः। विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं। विनाशं कीनाशो भजति धनदो याति निधनम्। वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा। महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ। जपो जल्पा शिल्पं सकलमपि मुद्रा विरचना। गतिः प्रादक्षिण्यक्रमणमसनाद्याहुतिविधिः। प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा। सपर्यापर्यायस्तव भवतु यन्मे विलसितं। सुधामप्यास्वाद्य प्रतिभयजरां मृत्युहरिणीं। विपद्यं ते विश्वे विधिशतमकाद्यादिविशदः। करालं यक्ष्वेलं कबलितवतः कालकलना। न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा। किरीटं वैरिं चं परिहर पुरः कैटभविदः। कटोरे कोटीरे स्खलसि जहि जम्बारिमकुटं। प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम्। व्युत्थाने तव परिजनोक्तिर्विजयते। स्वदेहोद्भूताभिर्गृणिभिरनिमाद्याभिरभितो। निषेव्ये नित्ये त्वामहमिति सदा भावयति यः। किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो। महासंवर्ताग्निर्विरचयति नीराजनविधिं। चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं। स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः। पुनस्त्वन्निर्बन्धादखिलपुरुषार्दैकघटनास्वतन्त्रं ते तन्त्रम्। क्षितितलमवातीतरदिदं। शिवशक्तिः कामः क्षितिरधरविः शीतकिरणः स्मरोऽहंसः शक्रस्तदनु च परामारहरयः। अमीहृल्लेखाभिस्तिस्त्रुभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम्। स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोर्निधायैके नित्ये निरवधि महाभोगरसिकाः। भजन्ति त्वां चिन्तामणिगुणनिभत्ताक्षवलयाः। शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः। शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम्। तवात्मानं मन्ये भगवति नवात्मानमनघम्। अतः शेषः शेषीत्ययमुभयसाधारण तया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि। त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परम्। त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा। चिदानन्दाकारं शिवयुवति भावेन बिभृशे। तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं। परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता। यमाराध्यन् भक्त्या रविशशिशुचीनामविषये। निरालोके लोके निवसति हि भालोकभुवने। विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकम्। शिवं सेवे देवीमपि शिवसमानव्यवसिताम्। ययोः कान्त्यायान्त्याः शशिकिरणसारूप्यशरणैर्विधूतां तर्त्वान्त विलसति चकोरीव जगति। समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजे हंसद्वन्द्वं किमपि महतां मानसचरम्। यदालापादष्टादशगुणितविद्या परिणतिर्यदा दत्ते दोषाद्गुणमखिलमद्भ्यः पयैव तमस्वादिष्टाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयाम्। यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टि शिशिरमुपचारं रचयति तटित्वं तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाचूरणशबलं चन्द्रसकलं धनुसौनासीरं किमितनिबध्नाति धिषणां धुनोतु ध्वान्तं नस्तुलितदलितेन्दीवरवनं घनस्निग्धश्लेष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमदनवाटी विटपिनां तनोतु क्षेमं नस्तव वदनसौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सुन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैर्बन्दीकृतमिव नवीनार्ककिरणम् अरालैः स्वाभाव्यादलिकलभसश्रीभिरलकैः परितं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचि किञ्जल्करुचिरे सुगन्धौ माद्यन्ति स्मरदहनचक्षुर्मधुलिहः।